त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती ह्रीन्नाम वित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् यार सुना लास्ट टाइम रसिया கோலப்பன் சார்ல இருந்து ஆரம்பிக்கணும். ஆரம்பிச்சது முடிச்சது இல்ல கோலப்பன் சார்ல ஆரம்பிக்கணும். இல்லையே கோலப்பன் சார் முடிச்சிட்டேனே. பாரு ஒரு நிமிஷம் நானே பாக்குறேன். எஸ்ல பாதி இருந்தது. எஸ் பிரேமா மாமி சொல்றேன்னு நினைக்கிறேன். I think or I remember doing Padmavati ji, Prema Mami எல்லாம் பண்ணாங்க. Let's do art. Ramakrishnan ji, सुने last week. सुने last week. लिया. हाँ सुने जी. सुने. Yes, something. Somebody said yes. Somebody was yes. Correct. Swaminathan ji சொல்லுங்க. ஓம் स्वामीनाथन जी சொல்லுங்க. ஓம் சஹனா பவது. சகனம் புனக்தோ சகவி. ஓகே. சஹனா பவது. சஹனா பவது. சஹனா பவது. சஹனௌ புனக்து. சஹனௌ புனக்து. சஹனௌ புனக்து. சஹ வீர்யங் கரவாவஹை. சஹ வீர்யங் கரவாவஹை. சஹ வீர்யம் கரவாவஹை. तेजस्विनावधीतमस्तु मा विद्विषावहै. तेजस्विनावधीतमस्तु मा विद्विषावहै. तेजस्विनावधीतमस्तु मा विद्विषावहै. ॐ शान्ति शान्ति शान्तिः. ॐ शान्ति शान्ति शान्तिः. ब्रह्मविदा आप्नोति परम्. ब्रह्मविदाप्नोति परम्. ब्रह्मविदाप्नोति परम्. तदेशाभ्युक्ता. तदेशाप्युक्ता. तदेशाप्युक्ता. सत्यं ज्ञानमनन्तं ब्रह्मा. सत्यं ज्ञानम् अनन्तं ब्रह्म. सत्यं ज्ञानमनन्तं ब्रह्म. यो वेद निहितं गुहायां परमे व्योमन्. यो वेद निहितं गुहायां परमे व्योमन्. यो वेद निहितं गुहायां परमे व्योमन्. सोऽश्नुते सर्वान् कामान् सः.
सोऽश्नुते सर्वान् कामान् सः सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशसम्भूतः तस्माद्वा एतस्मादात्मन आकाशसम्भूतः आकाशाद् वायुः आकाशात् वायुः आकाशात् वायुः वायोरग्निः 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 अग्नेर अग्निरापः अग्निरापः अद्य पृथिवी अद्य पृथिवी अद्य पृथिवी पृथिव्या ओषधयः पृथिव्या ओषधयः पृथिव्या ओषधयः ओषधीभ्योऽन्नम् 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 अन्नात् पुरुषः अन्नात् पुरुषः अन्नात् पुरुषः स वा एष पुरुषोन्नरसमयः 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 तस्येदमेव शिरः तस्येदमेव शिरः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयं दक्षिणः पक्षः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमुत्तरः पक्षः अयमुत्तरः पक्षः अयमात्मा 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 इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ततप्येष श्लोको भवति ततप्येष श्लोको भवति श्रीविद्याजी अन्नाद्वै प्रजाः प्रजायन्ते अन्नाद्वै प्रजा प्रजायन्ते अन्नाद्वै प्रजा प्रजायन्ते या काश्च पृथिवीगश्रुताः या काश्च पृथिवीगुश्रिताः या काश्च पृथिवीगुश्रिताः अथो अन्ने नैव जीवन्ति अथो अन्ये नैव जीवन्ति अथो अन्ये नैव जीवन्ति अतैनदपि यन्त्यन्ततः अतैनदपि यन्त्यन्ततः
अदैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते सर्वं वैदेन्नमाप्नुवन्ति सर्वं वै तेन्नमाप्नुवन्ति सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते येन्नं ब्रह्मोपासते येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते जातान्यन्नेन वर्धन्ते जातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि अद्यतेति च भूतानि अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्धन्नं तदुच्यत इति तस्माद्धन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् तस्माद्वा एतस्माद्धन्नरसमयात् तस्माद्वा एतस्माद्धन्नरसमयात् अन्योन्तर आत्मा प्राणमयः अन्योन्तर आत्मा अप्राणमय अन्योन्तर आत्मा अप्राणमय प्राणमयः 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 तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदथाम् तस्य पुरुषविधताम् तस्य पुरुषविधताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य प्राण एव शिरः तस्य प्राण एव शिरः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः व्यानो दक्षिणः पक्षः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः अपान उत्तरः पक्षः अपान उत्तरः पक्षः आकाश आत्मा आकाश आत्मा आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा पृथिवी पुच्छं प्रतिष्ठा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति सुप्रजा प्राणं देवा अनुप्राणन्ति
प्राणं देवा अनुप्राणन्ति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्च ये मनुष्या पशवश्च ये मनुष्या पशवश्च ये प्राणो हि भूतानामायुः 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 तस्मात् सर्वायुषमुच्यते तस्मात् सर्वायुषमुच्यते तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति सर्वमेव त आयुर्यन्ति सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते ये प्राणं ब्रह्मोपासते ये प्राणं ब्रह्मोपासते प्राणो हि भूतानाम् आयुः प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्मात् सर्वायुषमुच्यत इति तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् तस्मात् वा एतस्मात् प्राणमयात् तस्मात् वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः अन्योन्तर आत्मा मनोमयः अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदताम् तस्य पुरुषविदताम् तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य यजुरेव शिरः तस्य यजुरेव शिरः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः ऋद्दक्षिणः पक्षः ऋद्दक्षिणः पक्षः सामोत्तरः पक्षः सामोन्तरः पक्षः सामोन्तरः पक्षः आदेश आत्मा आदेश आत्मा आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा अथर्वाङ्गिरसं पुच्छं प्रतिष्ठा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति
तथप्येष श्लोको भवति तथप्येष श्लोको भवति शेखर जी यथोवाचो निवर्तन्ते यतो वाचो निवर्तन्ते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह अप्राप्याप्य मनसा सह अप्राप्याप्य मनसा सह अप्राप्य मनसा सह प्राप्य मनसा सह अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् न बिबेति कथाचनेति न बिबेति कथाचनेति न बिबेति कथाचनेति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् तस्मात् वा एतस्मान्मनोमयात् तस्मात् वा एतस्मान्मनोमयात् अन्योन्तर आत्मा विज्ञानमयः अन्योन्तर आत्मा विज्ञानमयः अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदताम् तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः तस्य श्रेतैव शिरः तस्य श्रेतैव शिरः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः ऋतं दक्षिणः पक्षः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः सत्यमुत्तरः पक्षः सत्यमुत्तरः पक्षः योग आत्मा योग आत्मा महपुच्छं प्रतिष्ठा महपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ततप्येष श्लोको भवति ततप्येष श्लोको भवति शकुन्तला जी धन्यवादः हरि ओम। विज्ञानं यज्ञं तनुते विज्ञानं यज्ञं तनुते विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च कर्माणि तनुतेऽपि च कर्माणि तनुतेऽपि च विज्ञानं देवा सर्वे
विज्ञानं देवा सर्वे विज्ञानं देवा सर्वे ब्रह्मज्येष्ठमुपासते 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 विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेत्वेद विज्ञानं ब्रह्म चेत्वेद तस्माच्चेन्न प्रमाध्यति तस्माच्चेन्न प्रमाद्यति तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा शरीरे पाप्मनो हित्वा शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति सर्वान् कामान् समश्नुत इति सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् अन्योन्तर आत्मानन्दमयः अन्योन्तरात्मानन्दमयः अन्योन्तरात्मानन्दमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदथाम् तस्य पुरुषविधताम् तस्य पुरुषविधताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः मोदो दक्षिणः पक्षः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः प्रमोद उत्तरः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा आनन्द आत्मा आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको जयमलजी आसन्ने वस भवति असन्नेव स भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् असत्ब्रह्मेति वेद चेत् असत्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद अस्ति ब्रह्मेति चेत् वेद
अस्ति ब्रह्मेति चेद्वेत सन्तमेनन्ततो विदुरिति सन्तमेनन्ततो विदुरिति सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य अतातो नुः प्रश्नाः अतातो नु प्रश्नाः उता विद्वानमुं लोकं प्रेत्य उता विद्वानमुं लोकं प्रेत्य उता विद्वानमुं लोकं प्रेत्य कश्चन गच्छति कच्छन गच्छति कच्छन गच्छति आहो विद्वानमुं लोकं प्रेत्य आहो विद्वानमुं लोकं प्रेत्य आहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुता कश्चित् समश्नुता कश्चित् समश्नुता सोकामयत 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 बहुस्यां प्रजा बहुस्यां प्रजायेत् येत् அது காதுல விழல எனக்கு என்ன சொல்லு बहुस्यां प्रजा ये येति बहुस्यां प्रजा येति बहुस्यां प्रजा येति सतपोतप्यत सदबोतप्यत सदबोतप्यत सतपस्तप्त्वा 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 इदगुं सर्वमसृजत इदगुं सर्वमसृजत इदगुं सर्वमसृजत यदिदं किञ्च यदित्तं किञ्च यदित्तं किञ्च तत्सृष्ट्वा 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 तदेवानुप्राविशत् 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 तदनुप्रविश्य ततनुप्रविश्य ततनुप्रविश्य सच्चत्यच्छाभवत् सच्चत्यक्षाभवत् सच्चत्यक्षाभवत् निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निलयनं च निलयनं च निलयनं च निलयनं च निलयनं च निलयनं च
विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत् सत्यं च नृतं च सत्यमभवत् सत्यं च नृतं च सत्यमभवत् यदिदं किञ्च यदिदं किञ्च यदिदं किञ्च तत्सत्यमित्याचक्षते तत्सत्यमित्याशक्षते तत्सत्यमित्याशक्षते शक्षते तदप्येष श्लोको भवति ततप्येष श्लोको भवति ततप्येष श्लोको भवति वैकुंठम जी हरि ओम जी हरि ओम असद्वा इदमग्र आसीत् असत्वा इदमग्र आसीत् असत्वा इदमग्र आसीत् ततो वै सदजायत ततो वै सतजायत ततो वै सतजायत तदात्मानः स्वयमकुरुत तदात्मानः स्वयम् ऋतः तदात्मानः स्वयम् तदृतः तदात्मानः स्वयमकुरुत तदात्मानः स्वयम् कुरुत तदात्मानः स्वयम् कुरुतः तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्कृतमुच्यत इति यद्वै तत्सुकृतम् यद्वै तत्सुकृतं यद्वै सुकृतं रसो वै सः रसो वै सः रसो वै सः रसगृह्येवायं लब्ध्वा नन्दी भवति रसगुह्येवायं लब्ध्वा आनन्दी भवति रसगुह्येव वायं लब्ध्वानन्दी भवति को ह्येवान्यात् कः प्राण्यात् को ह्येवान्यात् कः प्राण्यात् को येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् यतेष आकाश आनन्दो न स्यात् यतेष आकाश आनन्द्यो न स्यात् यदेष आकाश आनन्दो न स्यात् यतेष आकाश आनन्दो न स्यात् यतेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति एष ह्येवानन्दयाति एष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन्नदृश्येनात्मे निरुक्ते निलयने भयं प्रतिष्ठां विन्दते
यथा हेषैष एतस्मिन् दृशे नाप्यां ये निदृद निलयने वयं प्रदिष्टां विदत्ते यहेषैव एतस्मिन् दृश्येषां नाम यो निगृते निलयने वयं प्रदिष्टां विन्दते यदा ह्येवैष ये तस्मिन् दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते एता हेषैव एतस्मिन् दृश्येन अन्नाप्ये निगृते निलयने वयं प्रतिष्ठां विन्दते या यथा हेषैष एतस्मिन् दृश्येन नाप्यां ये निगृते निलयने वयं प्रतिष्ठां विन्दते अतसो भयं गतो भवति अदसो भयं कतो भवति अतोसो भयं कतो भवति यदा ह्येवैष ये तस्मिन्नुदरमन्तरं कुरुते यथा येषैवै यदा एतस्मिन्नुदर ह्येवैष यथा हेषैष यथा हेषैव वैष यदा ह्येवैष ये तस्मिन्नुदरमन्तरं कुरुते यथा हेवैष एतस्मिन्नुदर मन्तरं गुरुते यथा वैष एतस्मिन्नुदर मन्तरं कृते गुरुते अतस्य भयं भवति अददस्य भयं भवति अददस्य भयं भवति तद्वेव भयं विदुषो मन्वानस्य तदप्येव भयं विदोषमन्वानस्य तदेव भयं विदुषो मन्नवाप्यस्य तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति जयलक्ष्मी रामचंद्रन जी जी ஹரி ஓம் ஜி. இதுல அந்த செகண்ட் லைன்ல ததாத்மானகு ஸ்வயம் அகுருதல மேல டாட் எடுத்துடணுமா? ஆமா டாட் ஃபர்ஸ்ட் அசத்வா டாட் கிடையாது டாட் கிடையாது டாட் கிடையாது. அண்ட் ஓகே. அண்ட் இன்னொரு இடத்துலயும் அதே மாதிரி ரச ரஸ் அல்ல அது இல்ல, சாரி ஒரு நிமிஷம். இங்கேயும் டாட் கிடையாது. அங்க உண்டு இல்லையா ரசஹும், அங்க டாட் உண்டு இல்லையா? அங்கேயும் கிடையாது டாட். ரசக் ஹேவாயம் லப்வானந்தி பவதி. ஓ ஓகே அஸ்து ஜி, தேங்க் யூ ஜி. ईशास्माद्वातः पवते ईशास्माद्वातः पवते ईशास्माद्वातः पवते ईशोधेति सूर्यः ईशोधेति सूर्यः ईशोधेति सूर्यः ईशास्मादग्निश्चेन्द्रश्च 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 मृत्युर्धावति पञ्चम इति मृत्युर्धावति पञ्चम इति मृत्युर्धावति पञ्चम इति
सैषानन्दस्य मीमांसा भवति सैषानन्दस्य मीमांसा भवति सैषानन्दस्य मीमांसा भवति युवात् स्यात् साधु युवाध्यायकः युवा स्यात् साधु युवाध्यायकः युवा स्यात् साधु युवाध्यायकः युवात् स्यात् साधु युवाध्यायकः युवा स्यात् साधु युवाध्यायकः युवा स्यात् साधु युवाध्यायकः आशिष्टो दृढिष्टो बलिष्ठः आशिष्टो दृढिष्टो बलिष्ठः आशिष्टो दृढिष्टो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः स एको मानुष आनन्दः स एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः श्रोत्रियस्य चाकामहत् அதுக்கப்புறம் தான் வீடியோ சரியாதான் சொல்றீங்களா சரி. சரி சரியாதானே இருக்கு அதுக்கப்புறம் தான் ஸ்ரோத்ரிய சாக்காம சயேகோ மானுஷ ஆனந்தः ஜெயலட்சுமி ஜி இருக்கீங்களா ஜெயலட்சுமி ஜி உமா சபாபதி ஜி நீங்க சொல்லுங்க அறிவோம் ஜி सयेको मानुष आनन्दः स एको सयेको मानुष आनन्दः அது மாதிரி இல்ல சார் இது ச ஏகோ மனுஷ கந்தர்வானான்ட்டு இருக்கு நான் சொல்றத சொல்லுங்க மாமி இல்ல, सयेको मानुष आनन्दः स एको मानुष्य आनन्दः स एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः ते ये शतं मानुष आनन्दः ते ये शतं मानुष आनन्दः स एको मनुष्य गन्धर्वाणामानन्दः स एको मनुष्य गन्धर्वाणामानन्दः स एको मनुष्य गन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य शाकामहतस्य श्रोत्रियस्य शाकामहतस्य ते ये शतं मनुष्य गन्धर्वाणामानन्दाः ते ये शतं मनुष्य गन्धर्वाणामानन्दः ते ये शतं मनुष्य गन्धर्वाणामानन्दः स एको देवगन्धर्वाणामानन्दः
स एको देवगन्धर्वाणामानन्तः स एको देवगन्धर्वाणामानन्तः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य श्रोत्रियस्य शाकामकतस्य श्रोत्रियस्य शाकामकतस्य ते ये शतं देवगन्धर्वाणामानन्दाः ते ये शतं देवगन्धर्वाणामानन्तः ते ये शतं देवगन्धर्वाणामानन्तः ते ये शतं देवगन्धर्वाणामानन्दाः ते ये शतं देवगन्धर्वाणामानन्ताः ते ये शतं देवगन्धर्वाणामानन्ताः स एकः पितॄणां चिरलोकलोकानामानन्दः स एकपितॄणां श्लोकलोकानामानन्तः स एकपितॄणां स एकपितॄणां श्लोकलोकानामानन्तः स स एकः पितॄणां चिरलोकलोकानामानन्दः स एकपितॄणां शिरलोकलोकानामानन्तः स एकपितॄणां शिरलोकलोकानामानन्तः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य शाकामकतस्य श्रोत्रियस्य शाकामकतस्य ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः ते ये शतं पितॄणां शिरलोकलोकानामानन्तः ते ये शतं पितॄणां शिरलोकलोकानामानन्तः फस्ट् नन्दः नन्दाः எல்லாத்துலயுமே ஓகே स एक आजानजानां देवानामानन्दः स एक आचानजानां देवानामानन्तः स एक आचानजानां देवानामानन्तः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य शाकामकतस्य श्रोत्रियस्य शाकामकतस्य ते ये शतमाजानजानामानन्दाः ते ये शतमाजानजानां देवानामानन्ताः ते ये शतमाजानजानां देवानामानन्ताः स एकः कर्म देवानां देवानामानन्दः स एककर्म देवानां देवानामानन्तः स एककर्म देवानां देवानामानन्तः ये कर्मणा देवानपि यन्ति ये कर्मणा देवानभियन्ति ये कर्मणा देवानामभियन्ति ये कर्मणा देवानपि यन्ति ये कर्मणा देवानभियन्ति ये कर्मणा देवानभियन्ति श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य शाकामकतस्य श्रोत्रियस्य शाकामकतस्य ते ये शतं कर्म देवानां देवानामानन्दाः ते ये शतं कर्म देवानां देवानामानन्ताः
ते ये शतं कर्म देवानां देवानामानन्तः. நீ முடிக்கலாம்னு பார்த்தேன். ஐ திங்க் டைம் ஆயிடுது ஆல்ரெடி. டூ நெக்ஸ்ட் கிளாஸ். சரியா? நெக்ஸ்ட் கிளாஸ்ல we will start chanting together. அதுக்கப்புறம் ஏன்னா இந்த போர்ஷன் அப்புறம் விட்டு போயிட்டு இருக்கு. ஸோ அதனால ஃபர்ஸ்ட் ஹாஃப் நிறைய சொல்லி திங்க் வந்திருக்கும்னு நினைக்கிறேன். ஸோ அதனால கொஞ்சம் சேர்ந்து சாண்ட் பண்ணிட்டு அதுக்கப்புறம் we will teach. சரியா? ப்ராக்டிஸ் பண்றீங்களா? ஓம் சாந்தி சாந்தி சாந்தி. யதக்ஷர பதப்ரஷ்டம் மாத்ராஹீனம் யத்பவேத் तत्सर्वं क्षम्यतां देव नारायण नमोस्तुते. विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समक्षु पुरुषोत्तमा. अन्यथा शरणं नास्ति त्वमेव शरणं मम. तस्मात् कारुण्य भावेन रक्ष रक्ष महेश्वर. हरिः ओं तत्सत्. ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते. पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांतिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. नमस्कार. हरि ओम. धन्यवाद गुरुजी. हरि ओम जी. थैंक यू. हरि ओम जी. हरि ओम जी. हरि ओम जी. हरि ओम.